ओम श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरङ्करविराजितशङ्खचक्रकौमोदकी रसिजगं करुणासमुद्रं राधासहायमतिसुन्दरमन्तहासं पातालयेशमनिशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् श्रीभगवन्महिमानुवर्णनम् प्रथमं दशकम्। तान्द्रानन्दावबोधात्मिकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषात्मात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचाधिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीठापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीश मे वाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्याद्यदिच्छादिति परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे नीलीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्व मा पुस्तदात्मा तस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्तलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियां वीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरो दायकं सत्त्वरूपम् तत्पं धृत्वा ददासि त्वमहिम विभवा कुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकला यावलीकेलिकारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्त सन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलयो मारुताधारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेत् जीवा कथौ वा मधुरतरमिदं त्वत्वपुश्चित्रसार्धं नेत्रैश्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्तान् कामानजस्रम् इतरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं शुद्धं तं शक्रवाटी ध्रुवमभिलषति यत्तमत्तिव्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मन्तस्त्वं विशेषात्
ऐश्वर्यादीशते ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदे मधुरे चेतनास्पीतभाग्याः पञ्चात्मा रामये वेत्यतुत यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्कराधीश्वर विनयमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहश्चोपगीतम् अङ्गासङ्गा सदा क्षीरतिल विदसि न क्वापि ते सङ्गवार्ता तद्वादाकारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमोद्वतिलक प्रोद्भासि कालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् कण्ठोत्यन्मकराभकुण्डलयुगं कण्डोज्ज्वलकौस्तुभम् तत्रूपौ वनमाल्यहारपटलस् श्रीवत्सदीप्रम्भते केयूराङ्गतकङ्कणोत्तममहारत्नाम्बुलि याङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्कारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवातिज्जितम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिदानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोऽप्याश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णु विभो दत्तात्रिमधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन् नास्ते स्वभक्तेष्वपि तेनास्यापद कष्टमच्युत विभो त्वत्रूपमानोज्ञक प्रेमस्थैर्यमदा मया चापलबलात् चापल्यवातोऽथ भूत् लक्ष्मीस्तावकरामणीयक हृदये पेयं परेष्वस्तिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्ताधराम् एवं भूतमनोज्ञतान वसुधा निश्यन्तसन्दोहनम् त्वत्रूपं परचित्रसायणमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् वासिं शक्त्यपि शीतबाष्प विसरैरानन्दमोचोद्भवैः एवं भूततया हि भक्तभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकरमसात्मके त्वयि कलप्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैः लभ्या रमा वल्लभ निष्कामन्यतस्वधर्मचरणं यत्कर्मयोगाभिदं तद्दूरेत्यपलय्यतौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यास अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मलाः बोधे भक्तिपदे तवाप्य क्षितिता मायान्ति किं तावताम् क्लिष्ट्वा तर्कपते परं तव ब्रह्माख्यमन्ये पुनः छिद्रादर्पमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः
त्वद्भक्तिस्तु कदा रसा मृतचरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेश तत्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रता द्रुततरं वातालयादीश्वरम् इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमथभरसिन्धौ विपतिताः स्मरन्तो रूपन्ते वरदकथयन्तो गुणकथाः चरन्तो ये भक्त्यास्त्वयि खलु रमन्तो परममून् अहन्त्यान् मन्ये समधिगत सर्वाभिलषितान् गतक्लिष्टं कष्टं तव चरणसेवारसभरेभ्य नासक्तं चित्तं भवति बत विष्णु कुरु दयां भवत्पादाम्बोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुधृतां मदीयक्लेशौकप्रशमन दशानाम कियती न के लोकेऽस्मिन्नशि न मयि शोकविरहितां भवद्भक्ता मुक्ता सुखगति मसक्ता विदधते मुनिप्रौढं रूढां जगति खलु गूढात्मकतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति स्वस्वैरं सततपरिनिर्भात परचित् सदानन्दाद्वैतप्रसर परमज्ञ किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन् न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्तिस्तव च व्यचनं नैगमवचः भवेन्मिथ्यारत्या पुरुषवचन प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढोचे रूढाचे अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधो दयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थयमपरम् विदूय क्लेशान् मे कुरु शरणयुग्मन् धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमतते पादतुलसी परिग्राणे ग्राणं श्रवणमपि ते चारुचरिते प्रबुदादिव्याधिप्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमरसुख चित्रूपमुदीयात् उदञ्चत्रो वाञ्चो गलित बहुहर्षाशु निवसः यथा विस्मर्यासं दुर्पशमपीडा परिभवान् मरुद्गेहादीश त्वयि खलु परञ्चोऽपि सुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूदध्वरज गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तै भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रशिति विविधात् प्रलपितः पुरक्लिप्ते पादे वरद तव ते नेष्याम दिवसान् यथा शक्तिव्यक्तन् नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ
चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगिसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावती कल्यते भवतु पासनैयया कष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिपेर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्यमन् सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत् यात्महे भवदुपासनोन्मुखाः अस्फुटे वपुषते प्रयत्नतः धारये मतिशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् उद्वहेम भवतं विचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुःसुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन्निमिष मधुरताद्भुतात्मनां सान्द्रमोदरस्वरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदर्भरूपिणीं स्थितिं तत्समाधिमयि विश्वनायक आशिताः पुनरतः पर्युच्युतैः आरभे महि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत्त्वत्परात्म सुखकल्पदोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादितवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षु मोक्षरसिखक्रमेण वा योगवश्यमनिरं सदाश्रयै गृह्णयत्यजसु शून्यया शनैः लिङ्गतेऽहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी मुदतः साधमेव करणैर्निरीयते अग्निवासरव लक्षपक्षगैरुत्तरायण जुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्म नाद्यते ईयते भवतु पाशयस्तदा वेदसः पदमतः पुरैव वा तत्र वा पदपदे तवावसन् प्राकृतप्रलययेति मुक्तिताम् स्वेच्छया खलु पुरो विमुच्यते संविभिद्य जगदण्डमोजसाम् तस्य चक्षिति पयो महो निलद्यो या महत् प्रकृति सप्तकी कावृतिः तत्तदात्मकतया विशत्सुखी याति ते पदमनावृतौ विभो अच्छिरादिगति मीदृशी व्रजन् विच्युतिर्न भजते जगत्पथे सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं नं योगिसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनं व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्-प्राकृतप्रक्षये मायायां गुणसाम्यरुद्रविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तथा मृतं च समभून्नाप्नो नराते स्थितिः तत्रैकस्त्वमशिष्यता किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवः विश्वं च कार्यो विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामायुयुः येषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवत्सम्भवः
एवं च द्विपराधकालविगता वीक्षांसि शुक्षात्मिकां बिभ्राणि त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं मायार्थः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदुदुस्तस्या सह यत्प्रियान् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भगवान् वेदैतां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात् भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धि तत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैकमोधि बहुलं विष्णो भवत्प्रेरणाम् सोऽहं च त्रिगुणक्रमात् त्रिविधथा मासाद्य वैकारिकः भूयस्तैजस तामसाविति भवन्नाद्येन सत्त्वात्मने देवानिन्द्रियमानिनो कृतदिशा वाताकपाशश्विनः वह्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्यहं कृति मिलच्चित्याख्यवृत्त्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणसत्ताम तं पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित त्वद्बलात् शब्दात् व्योममतः सरस चित विभो पश्यन्ततो मारुतं तस्मात् रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् याद्याय धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसा एते भूनगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधयो देवैरमीभिस्तधाम् कन्नानाविदसूक्तिनिर्नुतिगणस्तत्त्वान्यमूल्यान् विशन् चेष्टाशक्तिमुदीर्य कटयन् हैरण्यमण्डौ व्यदाहम् अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्बिन्दन्न कृतश्च सहश्च चतुर्दश चतुश्च जगतु रूपौ विराटावयम् साहस्रैकरपादमूर्तनिवहैर्निःशेषजीवात्मकः निर्वातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्वर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पाद तलौ वदन्ति पादोत्वदेशमपि देवरसातलन्ते उल्पत्वयं खलु महातलमद्बुधात्मन् जङ्गे तलातलमतो सुतलं च जानु चिञ्चोरुभागयुगलौ वितलातले द्वे शूनीतरञ्जगणमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्थु हालं निरस्तव समस्तमयस्य सत्यम्
एवं जगन्मयतनो जगदाशितैरप्यञ्जै निबद्धवपुषे भगवन्नमस्ते तद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवदनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् लक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ विशेष्वियुगलं तव नासिके द्वे लोभद्रपे च भगवन्नगरात् नगरो नगरोत्तराष्टौ तारागणाश्च दशनाश्च शमनश्च दंशां मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणां मुखरं तमग्निः देवाभुजास्तनयुगन् तव धर्मदेवः पृष्टं स्वधर्मह्यदेव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुज मम्बुजाक्ष कुक्षसमुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः शोणीस्थलं मृगगणा पदयो न कांस्ते अत्युष्टसैन्दवमुखागमनं तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यस्तरित्समुदयस्तरवश्चरोम जीयादिर्दौ वपुरुनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव धर्मभाजाम् कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्दिरोगान् इति श्रीमन्नारायणीये विराटेहस्य जगदात्मत्तवर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योत्वं खलु सत्यलोकनिलये व्यापोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं लोभोऽस्तीतरजो विकारविकसन् नानाश्रिशिक्षारसः तोयो विश्वविसर्गदत्तहृदयस्तं स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसी वाणी मे नमः शिश्रव श्रुतिसुखां कुर्वन् तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णो पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यातमुत्पश्यताम् दिव्यौ वश्य सहस्रमत्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते बाते जगद्भ्यो बहिः शोकक्रोधविमोह ताद्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिष्यामावदादिद्विषः नानाभूषणरत्नदीपितदिशो राजविमानालयाः भक्ति प्राप्य तदा विदो न तपता
जीव्यन्ति दिव्या जनाः तत्ते दामनिरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् ज्ञानादिव्यवधू जनैर्विवृतां विद्युल्यता तुल्यया विश्वोन्मादनहृत्यगात्रलतया विज्योतिशान्ता शान्तराम् त्वद्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राङ्कृति श्रीवत्साङ्गितमातकौस्तुभमणिच्छायारुणं कारणं विश्वेशान्तव रूपमेक्ष विधि विधिस्तत्ते विभो पातु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रन्दिशम् आवृण्वाणमुदारमन्दहसिदस्यन्त प्रसन्नाननम् राजकम्बुगदारि पङ्कजधर श्रीमद् भुजमण्डलम् सृष्टुष्टुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमकमलभूत्वत्पादतो पादोदृशे हर्षावेशवशौ पदो निपतितः प्रीत्या कृतातीभवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादयः द्वैताद्वैतभवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विर्नम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरन् नितरां तश्चित्तगूढस्वयं सृष्टौ तं समुद्रैः स यः स भगवन्नुल्लासयोल्लाकताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे यादिमे लब्धजन्म ब्रह्मा भूयस्तत्त्वयेवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तां तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुख कृत्य तुल्यां सृष्टिं करोत्यनिधिनं न भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषान्तो सुप्तप्रबोधनसमाधि तदापि सृष्टिः पञ्चाशदब्धमधुना स्ववयोधरूपम् एकां पराधमतिवृद्य हि वर्ततेऽसौ तत्रान्तरातिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासम् दिनावसानेतरजो सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिङ्गे जगन्ति च त्वज्जठरं समेयुः तदेदमेका नवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने
प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवदाम्नाम् चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरुद्यतीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वाङ्खिल विश्वनाथ विभूत्य च त्वं जलगर्भशायीं त्रिलोक्यलोकानखिल प्रलीनां तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तथा तदृष्टिं तदस्वतीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं विलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्बोरुहकुट्मलन्ते कलेबराक्तोयपते प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्वान्तमलन्यकृन्तत् सम्पुल्लपत्ते नितरा विचित्ते तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विदिरावरासि स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितः पद्मयोनिः अनन्तभूमो मम रोगराशिं विरुन्धि वातालय वास विष्णु इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्राकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स कमलोद्भवस्थलहीनाभिपङ्केरुहे कुतस्विदितमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदन तामगात्विकसदष्ट द्रष्टुम्बुजाम् महानवविगोनितं कमलमेव तत् केवलम् विलोक्य तदुपाश्रयन्तवप्तनुं तूर्णालोकयन् स एष कमलोदरे महति निस्सहायो ह्यहं कुतस्वितदम्यम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतिनिश्चयः स खलु नालन्दाध्वना स्वयोगबलिविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेभरन् दृष्टवान् ततः सकल नालिका विवरमार्गमुगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिफलमाददे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबल दोलसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा रचष्टपरतुष्टधीर्भुजगभोग भागाश्रयम् किरीटमकुटो मकुटोल्लसत्कटकहारकेयूरयं मणिस्फुरितमेकलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभङ्गलतलोल्लसत् कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय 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 प्रभो हरे जय जय प्रभो पदमुपौषि विद्याधृशोः पुरुष्वधियमाशु मे भुवनि निर्मितौ वर्म कर्मटाम् इति द्रुहिणवर्णितस्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयीरचन दक्षता मक्षताम्
गृहाणमदनुग्रहं कुरु तपश्च भूयो विदे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे युधिर्यज्जिरमाददा मुदितचेतसौ वेदसं शतं कृततपस्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपातसीपीतवम् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्पभुवनत्रयीं प्रभवृते प्रजानिर्मितौ तथाविध कृपाभरो गुरु मरुत्पुराधीश्वर कमाशु परिपाहि मां गुरुदयोक्षितै वीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्य वर्णनम् वैकुण्ठवर्धितबलोत्भवत्प्रसादात् अम्बोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनिभूरुहमयानि तथा तिरश्चान् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्यागृहास्म्यतिरागविकोपभीतिः अज्ञानवृत्तिमिति मिति पञ्चविधां ससृष्ट्वाम् उद्धामतामसपदातविधानधूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत्तर तावत् ससज्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च तिर्यञ्चोये यादौ रुरोदखिल तेन स रुद्रनामाम् एकादशाह्वयतया च विभन्नरूपं रुद्रौ विदाय दयिता वनिता च दत्त्वं तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय स सादरन्त्यम् रुद्राभिषिष्टभयता कृति रुद्रसङ्गसम्पूर्यमान भवनत्रय पीतचेताः मा प्रजासृज तपश्चरमङ्गलाये याचष्टतं कमलभूर्भव दीरितात्मान् तस्यात सर्गरिसिकस्य मरीचि रत्रिः तत्राङ्गिरा क्रतुमणिः पुलः पुलस्त्यः अङ्गादजायत भृगश्च वसिष्ठदक्षो श्रीनारदश्च भगवन् भवदङ्गिदासः धर्मादिकान् भृसजन्नत तर्धमञ्च वाणिर्विदाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकतक्षमुखैः सन् मुखैस्तनूजैः उद्बोधितश्च विररामतमो विमञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याहं कुर्वन् निजाननगनात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाशितोऽभूत् जानुन्नुपायमत देहमजो विभज्य स्त्रीं पुंसभावमजन्मतु मनुधग्वधूभ्यां ताभ्यां च नानुशकुलानि विवर्धयन् स्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् इति श्रीमन्नारायणीये सृष्टिवै विद्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ
एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय वैकुण्ठलोकं प्रपीदिरे मारुतमन्दिरेश मनोज्ञनैश्वर्यसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनुपमन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदिक्षून् भवनौ विवक्षून् ध्वास्तौ जयस्थान् विजयोऽप्यरुन्दाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्मुस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सात्वितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गाद्भिर्गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ तं ब्रह्मयोगनभवैस्तिभिः माम् उपेतमित्यातपन् नगादीः त्वदीयभृत्यावत काश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादककष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वक अशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् उषान्यरुन्दान् निजवासनां दौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननतां ननवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्वाद्रिनदन् गदावान् ततो जलेशात् पदुषं भवन्तम् निशम्य प्रभ्राम गवीशयं स्वं भक्तैकदृश्य सकृपानिते त्वं निरुन्दिरोगान् मरुदालयेश इति श्रीमन्नारायणीये तनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयि शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नान् षष्ठारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्न स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूः अम्भोरुहाक्ष तव पादयुगौ प्रचिन्तीत् आहा विभो जलमहं न पिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्तद्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुटा समभव शिशु कोलरूपी अङ्गुष्टमात्रवपुरुपतितः पुरस्तात् भूयो तत कुम्भिसदृशस्व समजृम्भतास्त्वम् अम्बे तदाविदमुदीक्ष भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनिभिस्वैः कोसावचिन्त्य महिमा कितिरुत्थितो मे
नासा पुटात् किमु भवेदजितस्य मायाम् इत्थौ विचिन्तयति धातरिशैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम् तं ते निनादमुपकर्ण्य जनस्तपस्थाः तत्यस्थिताश्च मुनयो ननुभुर्भवन्तम् तत्तौत्र हर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तबालगिरवाङ्मुख घोरगोणः पूर्णप्रदीर्णजलतः परिपूर्णदक्षिणा तो तोतृन्मुनि शिरसयन्नव तीरितत्वम् तज्जलन्तदनु सङ्कुल प्रचक्रम् भ्राम्यत्किमिङ्गिलकुलं शोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा तदैत्यहततेन रसातलान्ते संवेशितां झटिति कूटकिटी विभो त्वम् आपातु कानविगणय्य सुरा चेतान् दंष्ट्राङ्कुरेण वसुधाम् मदस्दासुलीलम् अभ्युत्तरन् नतधरान् दशनाग्रलग्न मुत्ताङ्ग मुत्ताङ्कुराङ्कित इवादिकपीवरात्मन् उत्तूतघोरसलिलाजलिल् जलतेरुदञ्जन् क्रीडावराह वपुरीश्वर पाशिरोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूमिद्धरण वर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवद वर्णनम् हिरण्याक्षन्तावद्वरत भवदन्वेषणकरम् चरन्तं सावर्ते पयसि निजजङ्गा परिमिते भवद्भक्तो गत्वा तपटपटुधीर्नारदमुनिः शनैरुचे नञ्जमपि निन्दं स्तव फलम् तया तमायावी विष्णु हरति भवदीया वसुमती प्रभाव कष्टं किमिदमिति तेना विगदितः तदन् क्वासौ क्वासा विदितमुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं जितसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्टा शिरसि चकितां स्वेन महसा पयोदावादाय प्रसभ मुदयुक्तां मृतविधौ गदापानौ दैते त्वमपि हि गृहीतो न तदतः युयुद्धेन क्रीडन् घटघट प्रभोद्घुष्टव्यताम् रणलोकोत्सुक्यान्मिलिति सुरसङ्गे नियुञ्जा सन्ध्यात प्रथममिति धात्रा जगदिशे अवेदोन् गदोन्मत्ते तस्मिंस्तव खलु गतायां भुवः गदागादाद्भूमौ यटिति पतिताया महभोः मृदुस्मेरास्य त्वं तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि ददानोरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् समायुष्टो मुष्टा सकलु विदुधं स्वां समतनोत्
कलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विदुते ततो मायाचक्रे विदतगणरोषान्तमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरमेघ्नं तमसुरं स्वपादङ्गुष्ठेन श्रवण पदमूले निरवधीः महाकाय सोऽयं तव चरणपाद प्रमदितः गलद्रक्तो वक्त्रतपतऋषभिश्लाघितभतिः तदा त्वामुद्धाम प्रणतभर विद्योतिहृदयाः मुनीन्द्रास्तान्द्राभिस्तुतिभिरनुवन्नध्वरतनुः क्वचिच्छन्दो रोमस्वपि कुश गणश्चक्षुषि घृतम् चतुर्होतारोभ्रौ श्रुकपि वदने चोदरयिडा गृहाजिह्वायां ते परपुरुषकर्णे च समसः विभो सोमो वीर्यौ वरदगलदेशेऽभ्युपसतः मुनीन्द्रैरित्याभिपन्नमुखैः मोदितमनाः महीयस्त्वामूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्णं सम्प्राप्तः सुकरसि विहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपत इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् अनुस्मृततावताङ्घ्रियुग्मः तमनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं सरितं ते कथयन् सुखं निलीय समये खलु तस्य कर्दमाप्यः गृहिणश्चाय भवस्तधीरीय वाचाम् ऋतसर्गरसो निसर्गरम्यम् भगवं स्थामयतुं तमास्तिसेवे गरुडोपरि कालमेघ कम्रं विलसत्केलिसरोजपाणि पद्मम् असितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कब्दमाय सुवते पुलकावृताय तस्मै मनुपुत्रीं तयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्ठा गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टसः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो निवात्मा व्यहरद्देवपतेषु देवहूत्यां शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामत देवदेवहूत्यं कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्म तत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मद सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम
चतुर्दशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसत्ता बन्धकृत्येष्वसक्ता प्रमृतकृतुपरुन्दे भक्तियोगस्तु शक्तिं महदनुकमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै नगाधीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरितः पञ्चविंशः इति विदितविभो विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै नगाधीः प्रकृतिगणगुणौघैर्नाच्यते पूरुषोऽयं यदि तु सजति तस्यान्तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्य पेयात् कपिलतनुरतित्वं देवहूति नगाधीः विमलमतिरुपाक्तैः रासनाद्यै मदङ्गम् गरुडसमधिरूढम् दिव्यभूषायुधाङ्गम् उचितुलितसमैलम् शीलयेतानुवेलम् कपिलतनुरिति त्वं देवहूत्यै नगाधीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरि लोकप्रत्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्यो विजेत्री कपिलतनुरिति त्वं देवहूत्यै नगाधीः अह बहुलहिंसा वञ्चितास्ते कुटुम्बं प्रतिदिनमनुष्पुष्णन् श्रीचितोद्बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै नगाधीः युवति जठरखिन्नो जातबोधोऽप्यखण्डे प्रसवगलितबोध पीडयोर्लभ्यवाल्यं पुनरपि बत मुह्य एव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै नगाधीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी महिनीतमकामं कर्मदूत पदकं कपिलतनुरिति त्वं देवहूत्यै नगाधीः इति सुविदित वेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य सङ्गतो योगी सङ्गैः विमलमतिरतो दासौ भक्तियोगेन मुक्त्वा त्वमपि जनहितार्थौ वर्तते प्रागुदीचां परमतिमुपहूत्यै तत्पदाम्बोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान् मे गुरुपवनपुरेश त्वय्युपादस्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्च धनयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वदाञ्च स्वाहां हविर्भुजि सति गिरिशे त्वदंशे मूर्तिर्षि धर्मगृहिणी सुशिवे भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषो नुनुवुत्सरौकाः
दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सर तपः समराभिलव्यैः पर्याय निर्मितपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतं सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं बाधुमान् बदरिकाश्रममद्य वासीः शक्रोत ते शमको बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारं कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिकै विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां वेदस्वयाथ जगदोय मृदु आसभाजाम् बीत्याल मङ्गज वसन्त तरोङ्गनावः मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः तं विस्मयेन परितस्तुव तामतैषां प्रादर्शयस्व परिचारक कातराक्षी त्वं मोहनाय मिलिता मदनादयस्ते त्वद्दासिका का परिमेलै किल मोहमापुः दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनिं पुनरुर्वशीं तां दृष्ट्वोर्वशी तव तथाञ्चलिशं यशप्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारा तत्तोऽधिको वरद कृष्णधनुस्त्वमेव रक्षस्तु धातुरखिलालनया रजोण्डः ज्ञात्या धृतस्त्वयि त्वयि च कष्टमशान्ति रासीत् येनौव्यरुन्द स भवद्धनुमेव शर्वम् यज्ञे च वैरपिशुने वसुधाव्यमानीत् कृद्देशमादित मखस्तु कृतशीषः देवप्रसादितहरादतलब्धजीवः त्वत्पूरितप्रदुवरः पुनरापशान्तिं तत्त्वं प्रशान्तिकरमपाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचि नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगदिशरणं गतोऽभूत् अङ्गे पितुसुरुचि पुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति श्रुतोधिरोक्षन् आचिक्षिपे किल शिशुस्तुतरां सुरुच्या तुस्सन्त्यजा खलु यद्भवत् विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरक्तिनिहतस्तगतो निजाम्भाम् तापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं विशशेव विशशे ईशलेशमशंसम् आकन्यसोऽपि भवतच्छन निश्चितात्मा मानी निरेतनगरात्सिल पञ्चवर्षः तङ्गेष्टनारद निवेदितमन्त्रमार्गः त्वामारराद तपसा मधु काननान्ते ताते विषण्ण हृदयेन गरीङ्गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बाढस्त्वदर्पित मनाक्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमाथान् तावत् तपोबल निरुत्सहिते दिगन्ते देवातिथिरस्त्वदुमुदय करुणाद्रचेताहं त्वद्रूपचित्रसनिलीनमतेः पुरस्तात्
आविर्भू बभूवित विभो गरुडाधिरूढः तद्दर्शन प्रमद भारतरङ्गि तन्तं दिव्यान् विमग्नमिव रूपरतायने ते तुष्टुषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि धरेण तदादरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषतास्व त्वमवगम्यदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचुषि त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः प्रेमे चिरन् भवदनुग्रहपूर्णकामः ताते गते च वनमादृत राज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो मनुज्ञा शान्त्या प्रसन्नहृदया धनधातुपेतात् तद्भक्तिमेव सुदृढा मधृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समं ध्रुवपते मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलतीर्थं वातालयाधिपि वातालयाधिप निरुन्धि मम मयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः स तेन नाम तद्दोषव्यतितमतिश्च राजवर्यः तत्पादे निहितमना अनङ्गतो पापोऽपि क्षितितल पालनाय वेनः पौरादैरुपनिषितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् रोचक्रे तव यजनान्यनं न्यरौषीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति तन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशाम नायिवेनः तन्नाशाखल जनभीरुकैर्मुनीन्द्रैः तन्मात्रा परिरक्षिते तदङ्गैः प्रत्याङ्गे परिमतितः धूरुदण्डात् तोदण्डे परिमतिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपतिष्ठैः योद्यातैः परिणुतं भाविभूरिवीर्यः वेनात्याकबलितसम्पदन् दरिद्रीम् आक्रान्तां निजधनुषा तमामकाशीः भूयस्तान् निजकुलमुख्यवत्स युक्तैः देवाद्यैः समुचित चारुभाजनेषु अन्नादीन् यभिलषितानि यानि तानि स्वच्छन्दं सुरभि तनु मधु दुहस्त्वम् आत्मानि यजति मखैस्त्वयि हृदामन् आरब्धे शततमवाजिमेदयाधे पद्दालुशतमकयेत नीचवेषः कृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्दाने कमलभवे कृतो समाप्तौ साक्षात् त्वं मधुरिपु मैक्षता स्वयं त्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपद कथानि देव तत्रस्तं मुनिनिवहं हितानि संशन् ऐशिष्टाः सनकमुखान्
मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्प्रतुभपुरीश सत्वरं मे रोगौघं प्रशमय वादगेहवासिन् इति श्रीमन्नारायणीये प्रतिचरितवर्णनं नाम अष्टादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एक एकोनविंशं दशकं प्राचेतसका तानुवर्णनम् प्रतोस्तु नत्वा प्रभुधर्मकर्मतः प्राणी प्राचीनपर्षिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसस्कृतान् अजीदनत्वत्कर्माकुरानिव पितुः शिक्षा निरतस्य शासनात् भवत्तपस्या विरता दशापि ते पयोनिधिं पश्चिममीत्य तत्तडे सरोवरं सन्ददृशु मनोहरम् तदा भवतीतमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्तत मस्तवस्तवम् तवं जपन्तस्तममी जलान्धरे भवन्तमासे विशतायुतं समाः भवत्सुखास्भवाद प्रसादमीश्रियान् बभूव कालो ध्रुवन् न शीघ्रता तपोभिदयेषा मतिमात्रबद्धिभिः तः ज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पदगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिर दञ्चितद्युतिः प्रचेतसां तावद याचतामि तामपि त्वमेव कारुण्यभराद्व प्राणदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदाम् अवाप्य कान्तां तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीम् सुतोस्तु दक्षो ननु दक्षिणा च मां प्रयास्ततेतिं न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृदा दहन्तो दृहिणी न वारिताः द्रुमश्च दैतान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च दुसुदं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तदाविधम् दः त्वमीशवातालयनात् पाहि माम् इति श्रीमन्नारायणीये प्राचीतसकर्तानुवर्णनं नाम एकोनविंशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अत विंशतितमं दशकं ऋषभयोग योगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेध्रराजा दुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्टै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैः स्वं राज्ञस्वतुल्यं स्तुतमत्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोददा बर्हिषि विश्वमूर्ते नाभिप्रियायामत मेरुदेव्यां त्वमंशतो भूर्षभाभिधानः
अलोकसामान्य गुणप्रभाव प्रभाविता शेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवि कथः किलानन्दपदं पदन्ते इन्द्रत्वदुत्कर्ष कदा कथा कृताद मशात् ववर्षनास्मिन् च नाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेण प्रददा स्ववर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अतो बृहन्नाद् मरदाशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मन् न वा भवन् योगभिराण्यवान्ये पपालयन् भारतवर्षकण्ठं कैकात्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्र मध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंसवृद्धिम् अदा जलो मत्तपि शासचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नं साविलीनः क्षयवृतं घोमृगकाकचर्यं चिरञ्चरन्नाप्यपरं स्वरूपम् दवाहृदाङ्गकुटकाचले त्वं तापान् ममापाकुर्वातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवत् उपासना प्रकारवर्णनम् मध्योद्भवे भुवैलावृतनाम्नि वश्ये गौरीप्रदानवनिता जन मातृभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संशये त्वं भद्राश्वनामकहिलावृत पूर्ववर्षे भद्रश्ववोद्भिर्ऋषभिः परिणूयमानम् कल्पान्धगूढनिगमोद्धरण्यप्रवीणम् ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेष ललितस्मित शोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्येषु तीचि खलु रम्यघनानि वर्षे त्वद्दर्शनादमनुवर्य सपर्यमानम् भक्तैकवत्सलममत्सरहृत्सुवान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वक्षं हिरण्मय समह्वयमौतराहम् आसीनमधृते मध्रि आसीनमद्रिधृति कर्मट कामटाङ्गं संसेवते पृथुगणप्रवरो यमायं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्यां संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्रा घनपृष्ठ गरिष्ठवैष्मा त्वं पाहि विघ्ननुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजं
सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः त्वमुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् लाक्षेकरूपमयी चान्मल इन्दुरूपं द्वीपे भजन्ति कुशनामणि वह्निरूपं क्रौञ्जीभूरूपमत वायुमयं च शाखे त्वां ब्रह्मरूपमपि पुष्करणानि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैः गृहैश्च पुच्छादिकेष्वव कल्प्यमानैः कंशिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्दिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाढ गणाभिर्जुष्टं भजे हरगतान् मुरुगेहनाथम् इति श्रीमन्नारायणीये जम्बूद्वीपे पादिषु भगवत् उपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथाग्रहाश्रमे गुरोर्गरि गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममृत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन् नाम युते सुते रतिं समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भियां पुरा मनत्वत्स्मृति वासना बलात् रुहावनारायण नामकं सुतम् दुराशयस्यापि तदा निर्गतत्वदीयनामाक्षरमात्र वैभवात् पुरोभिपेतोद्भवदीयपार्षदाः तच्चतुर्भुजाः पीतपट मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतीत्यार्दुर्दु दुर्बलादमी निवारितास्ते च भवज्जनैः तदीयपापन् निखिलं न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि बोधष्टनमस्ति पण्डिताहं न निष्कृति किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्या विहिता वृतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवातु निकृन्ति तिद्वयीम् इति प्रभो तत्पुरुषा बभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिकृतां यदग्रही नाम भयाकुलो हरेः इति प्रभो तत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यभोगान् महिमास्य दादृशः यदाग्निरेदांसि यदौषधं गताम् इति प्रभो तत्पुरुषा बभाषिरे इति रीतैः याम्यभटैरपाश्रितम् भवद्भटानां च गणे तिरोहिते भवत्स्मृति कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करा वेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिशिक्षतुच्छकैः सदैव वातालयनात्। इति श्रीमन्नारायणीये
अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अतो अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः तत्सेवनौ व्यधित सर्गविवृत्तिकामः आविर्बभूवि तदालसदष्टबाहुः तस्मै वरं ददिततां च वधूमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मागमापुः नैकत्र वासमिषये स मुमोच शापं भक्तोत्तम ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुषित्रिभिः कुलौकान् दौषित्रसूनुरत तस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजापयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिर सप्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्शय सुतस्य जीवम् तस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्तम् तोत्रम् च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषा ननुते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन् वभजद्भवन्तं तस्मै मृणालधवल्लेन सहस्रशीर्ष्णां रूपेण बद्धनुति सिद्धगणाकृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः तदात्मतत्त्वमनुगृह्य तिरोदनधात त्वद्भक्तमौलिरत सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः रेकरहितो ललितं चचार विलयाय भवत्प्रनुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृत वल्लभमङ्गजारिं तं शङ्करं परिहसन् नुम याभिषेपे निःसम्भ्रमस्त्वयमयाचित शापमोक्षः वक्त्रासुरत्व उपगम्य सुरेन्द्र योधी भक्त्यात्मतत्त्वकथनैः समरे विचित्तं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोत तापीतान् हृद सुहृतो मरुतो बिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते